वनम् वृजाः हस्ताभ्येन सुधा कुम्भादिनीं हलान् खड्वाङ्गम् कटिपूर्वम् दशपुरस्तारि गर्वापहम् सदानन्दनादस्वरूपस्वभावम् चिरञ्जीवनाधार संसारतीर्थम् भविष्यज्जगत्सृष्टिकर्तारमीशम् नमो मारुतिम् ब्रह्मदत्तार्थभाष्यम् पूर्वे तु वानरम् वक्रम् कोटिसूर्यसमप्रभम् दंष्ट्राकराळवदनम् मृगुडीकुटिलेक्षणम् ॐ नमः पञ्चवदनाय पूर्वमुखे कपिसिंहाय सकलशत्रुसंहरणाय ॐ महाबलाय स्वाहा अन्वन्तु दक्षिणे वक्रम् नारसिंहमहाद्भुतम् अत्युग्रतेजोज्वलजम् भीषणम् भयनाशनम् ॐ नमः पञ्चवदनाय दक्षिणमुखे कराळनृसिंहाय श्रौं सकलभूतभ्रमणाय स्वाहा वस्तुमेकम् वक्रम् वक्रतुण्डमहाबलम् सर्वरोगप्रशमनम् विषभूतादिकृतनम् ॐ नमः पञ्चवदनाय पश्चिममुखे वीरगरुडाय श्रियं सकलविषहराय स्वाहा उत्तरे सूकरे वक्त्रं कृष्णादित्यमहोज्ज्वलम् पातालसिद्धिलक्ष्मणान्वररोगादिनाशनम् ॐ नमः पञ्चवदनाय उत्तरमुखे आदिवराहाय ग्लौं सकलसम्पत्कराय स्वाहा ऊर्ध्वाहयानेन घोरदानकान्तकरम्बरम् येन वक्त्रेण वीरेन्द्र सर्वविद्याविनिर्जयः ॐ नमः पञ्चवदनाय ऊर्ध्वमुखे हयग्रीवाय हसौं सकलजनवशीकरणाय स्वाहा ॐ नमो भगवते आञ्जनेयाय महाबलाय हनुमते स्वाहा श्रियों वीरगरुडाय ग्लौं शोकरवक्त्राय हसौं हरयनयाय सर्वकार्यसाधकाय सर्वविषज्वराय स्वाहा